ॐ श्रीगुरुभ्यो नमः. శ్రీమద్భగవద్గీత 15వ అధ్యాయం పురుషోత్తమ యోగం 12వ శ్లోకము. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. సమస్త జగత్తును ప్రకాశింపజేయు సూర్యచంద్రాగ్నుల తేజస్సు నా తేజస్సే అని తెలుసుకొనుము. యదాదిత్యగతం యదాదిత్యగతం తేజో తేజో యదాదిత్యగతం తేజో యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం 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 జగద్భాసయతేఖిలం. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం. యచ్చంద్రమసి యచ్చంద్రమసి యచ్చాగ్నౌ యచ్చాగ్నౌ యచ్చంద్రమసి యచ్చాగ్నౌ యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో తత్తేజో విద్ధి విద్ధి మామకం మామకం తత్తేజో విద్ధి మామకం తత్తేజో విద్ధి మామకం. యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. యదాదిత్యగతం యదాదిత్యగతం తేజో తేజో యదాదిత్యగతం తేజో యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం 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 జగద్భాసయతేఖిలం. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం. యచ్చంద్రమసి యచ్చంద్రమసి యచ్చాగ్నౌ యచ్చాగ్నౌ యచ్చంద్రమసి యచ్చాగ్నౌ యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో తత్తేజో విద్ధి విద్ధి మామకం మామకం తత్తేజో విద్ధి మామకం తత్తేజో విద్ధి మామకం. యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. యదాదిత్యగతం తేజో యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం జగద్భాసయతేఖిలం. యచ్చంద్రమసి యచ్చాగ్నౌ యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం తత్తేజో విద్ధి మామకం. यदादित्यगतं तेजो। यदादित्यगतं तेजो। जगद्भासयतेऽखिलम्। जगद्भासयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ। यच्चन्द्रमसि यच्चाग्नौ। तत्तेजो विद्धि मामकम्। तत्तेजो विद्धि मामकम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। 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 यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलम्। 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 यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। सर्वं श्रीकृष्णार्पणमस्तु।